परिवर्तुदे नमः पयस्नानं समर्पयामि पयस्नानं पुरुख एवेदघो हाँ ओछो नहीं। हेलो फ्रेंड्स, गुड मॉर्निंग, जय स्वामीनारायण, जय श्री कृष्ण, राम राम। तो अत्यारे आपणे जाई छे अमारा गामना स्वामीनारायण मंदिर में पाटोत्सव है, तो पाटोत्सवना दर्शन करवा माटे अने अभिषेक पण छे। तो साथे आपणे अभिषेकना दर्शन करवा जाशुं अने साथे तमने पण अभिषेकना दर्शन करावीश। तो चालो जाईए आपणे स्वामीनारायण मंदिरे अमारा गामना। तो जो अत्यारे मारा मम्मी पण रेडी थईने आवे छे, हूँ अने मम्मी जाई छीए मंदिरे दर्शन करवा माटे। तो चलो फटाफट आपणे पहुंची जाए मंदिरे। फाइनली आपणा स्वामीनारायण मंदिरे आवी गया छीए। तो जो केटलुं मस्त मजानुं मंदिर छे, अंदर जाशुं अने भगवानना पण आपणे दर्शन करशुं। तो सौथी पहेला तो न्याकने रंगोળી बनावेली छे, ए हूँ तमने बताड़ीश। जो अहींया सरस मजानी रंगोળી बनावेली छे। हसे हस्ते साक्षात् जलमादाय ओम विष्णुर्विष्णुर्विष्णुः ओम श्रीमद्भगवद्महापुरुषस्य श्री पुरुषोत्तम नारायणस्य चाज्ञा प्रवर्तमानस्य अद्य श्री ब्रह्मण द्वितीय परार्धे श्री ब्रह्मावर्तिक देश कुमारिका नाम क्षेत्रे कच्छ देशे वाडासर नगरे श्री स्वामी नारायण देवालय पवित्र तीर्थ नद्याद्याः पवित्र तटे देव ब्राह्मण साध्वादिनं च सन्निधौतात् महामंगलप्रद विक्रम संवत दिवस भगवानना चरण समर्पित करजो। हवे सौप्रथम पाद्यम भगवानना चरणमां पाणी अर्पण करजो। गंगोदकं सुरश्रेष्ठं सुवर्णकलशे स्थितं गन्धपुष्पाक्षतैर्युक्तं पाद्यं श्रीकृष्ण गृह्यतं सांगस परिवार संप्रदे नमः पाद्यं समर्पयामि। अथ अर्घ्यं हाथ ऊपर गंध पुष्पादि संयुक्तं श्रवणपात्रे जलम अर्घ्यं ग्रहण देवेश भक्तानां अभयप्रदं सांगस परिवार बुधे नमः अर्घ्यं समर्पयामि। अथ आचमनीयं मुख ऊपर देव देव नमस्तुभ्यं पुरुषोत्तम श्री हरे मया दत्तमिदं तोयं गृणीष्वात्मनीयकं सांगस परिवार बुधे नमः आचमनीयं समर्पयामि। मलापकर्षं स्नानं मस्तक ऊपर नदीनां चैव सरसां मया नीतं शुभं जलं गृहाण स्नान मन्त्रेण प्रभो स्नायमर्पितं सांगसुरभुदे नमः मलापकर्ष स्नानं समर्पयामि। अथ पंचामृत स्नानं पंचामृत शर्करारस संयुक्तं पयोदधैर्यं मधु पंचामृतं मया नीतं स्नानोत प्रतिगृह्यतां सांगसुरभुदे नमः पंचामृतं समर्पयामि। परिवर्तुदे नमः पयस्नानं समर्पयामि। पयस्नानान्ते शुद्धोदक स्नानं समर्पयामि। शुद्धोदक स्नानान्ते चंदनं तुलसीपत्राणि समर्पयामि। अथ दधि स्नानं हवे दही पयसस्तु समुद्भूतं यदमलमण द्रव्ययोगतः तया दद्यानीतं मया देव स्नानार्थं प्रतिगृह्यतां सांगस परिवार मुदे नमः। दधि स्नानं समर्पयामि। दधि स्नानान्ते शुद्धोदक स्नानं समर्पयामि। शुद्धोदक स्नानान्ते तुलसीपत्राणि समर्पयामि। अथ घृत स्नानं घी घी ने मत बेबेड़ो से घी नवनीत समुत्पन्नं सर्व संतोषकारक यज्ञानं देवताहारं घृत स्नानं मर्त्वये स्नानं समर्पयामि। नमः घृत स्नानं समर्पयामि।
वृतस्नानान्ते शुद्धजलस्नानं समर्पयामि शुद्धजलस्नानान्ते तुलसीपत्राणि समर्पयामि अथ मधुस्नानान्ते शुद्धजलस्नानं समर्पयामि शुद्धजलस्नानान्ते तुलसीपत्राणि समर्पयामि अथ शर्करास्नानं साकर 100 समद्भूतं शर्करां सुमनोहरामलापहारिणि स्नातुरानन्दवं त्वं मयार्पितं साङ्गस्मृतिमुदे नमः शर्करास्नानं समर्पयामि शर्करास्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते चन्दनं तुलसीपत्राणि समर्पयामि अथ सुगन्धिद्रव्यवासाढ्यं विष्णुतेन मनोहरं वाञ्छितं सर्वलोकानां भगवान् प्रतिगृह्यतं साङ्गस्मृतिमुदे नमः सुगन्धितैलस्नानं समर्पयामि सुगन्धितैलस्नानान्ते शुद्धोदकस्नानं समर्पयामि शुद्धोदकस्नानान्ते तुलसीपत्राणि समर्पयामि केसर जल तो भगवान स्नान कराओ सांगसपरिवारसमुदे नमः केसर जलं स्नानं समर्पयामि केसर जल स्नानान्ते शुद्धोदकस्नानं समर्पयामि समाधिस्थितिकारकः कृष्णार्चासापन्करघोरद्विकलितारकः प्रकाशरूपो निर्दम्भः सर्वजीवैतावः भक्तिसम्पोषको अग्नि चतुर्वर्गः फलप्रदः निर्मत्सरो भक्तर्मबुद्धिदातादिभावना अभयोर्ब्रह्मधामदेशिकश्चायादितः पारसमुद्राप्रसन्नदेशनासेनाचनः उदारसर्यानदेशधर्मप्रोक्तकः करिशर्वधर्मदलनो वैष्णवकर्तुकारकः पंचायतन सन्मानो निष्ठिकवर्तभक्तवत्सलो दीर्घदर्शी षडर्मि विजयक्षमः निरहङ्कृतिर्मोहरुचिस्वरूपमार्गः नियमकश्च उपशमस्थितिर्निर्वाण गुरु अजातवीर्यर्लोभो महापुरुषात्मदः अखण्डितार्षमर्यादो व्याससिद्धान्तबोधकः मनोनिग्रहयुक्ति सदाचार प्रियतर पुण्येश्वर कीर्तनः सर्वमंगल सद्रूप नाना गुण विचेष्टिता बोलो श्री हरि कृष्ण महाराज श्री घनश्याम महाराज श्री राधा कृष्ण देव जय श्री स्वामी नारायण भगवान सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपाद सभूमितो सर्वतस्पृत्वात्यतिष्ठद्दिशाङ्गुलं पुरुष एवेदघं सर्वे जगुस्तं जचवायं ईशानो जदन्नेनातिरोति एतावायस्य महिमात् ध्यायाश्च पुरुषः पादस्य विश्वाभूत्राणि त्रिपादस्याभ्यतं देवी त्रिपादोर्ध्वोदे पुरुषः पादसेहाय भवत् पुनः ततो विक्वं व्यक्रामत्साशनान शने अपि ततो विराडधायत विराज अधिपूर्णः सजात अत्यधिचत पश्चात् भूमिमतो पुरा बोलो श्री हरि कृष्ण महाराज तस्मात् यज्ञात् सर्वभूतः सम्भृतं मृगदाज्यं पशुंस्तांश्चक्रे वायव्या नारण्या ग्राम्याश्च जे तस्मात् यज्ञात् सर्वभूतऋचः सामानि जग्निरे छन्दागुंसि जग्निरे तस्माद्यजुस्तस्मादजायत तस्मादश्रा अजायन्त जे केचो भयादतः गावोह जग्निरे तस्माज्जाता अजावय तै जग्नं बर्हिः प्रोक्षन्
बोलो श्री कृष्ण महाराज की जय। जतुरुखं व्यदधुः कथिता व्यकल्पयन् मुखं किमस्यासि किं बाहु किमूरुपाद्य उच्यते ब्राह्मणस्य मुखमासीत् बाहुराजन्य कृतः गुरुतद्वैष्यः पद्भ्यां गुंशूद्र अजायत चन्द्रमा मनसो जातश्चक्षुः सूर्यो अजायतः श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्या आसीदन्तरिक्षगुं श्रीष्णोद्योः समवर्तत पद्भ्यां भूमिदिशः श्रोत्रात् तथा लोकात् अकल्पयन् चतुर्मुखेण हविषादेव जग्नमतन्वत वसन्तोऽस्यासीदाज्यङ्ग्रीक्व इमः शरदविः सप्तास्यासन् परिधयस्त्रिः सप्तसमिदः कृताः देवा जद्यज्ञन्तन्वान अबध्नन् पुरुकं पशुं जग्नेन जग्नमयजन्त देवास्तानि धर्माणि प्रथमा न्यासन्न तेहनाकं महिमानः सचन्द्रजत्र पूर्वे गणेश्याम महाराज श्री स्वामिनारायण भगवान श्री राधा कृष्ण देव श्री नर नारायण देव હવે અત્યારે આની વ્યવસ્થા કરી લેજો અને આપના ઠાકોરજી રેડી થાય ત્યાર પછી આપણે અન્નકોટની આરતી કરવાની છે અને અત્યારે તમે બધા માનસી પૂજા કરી લો કારણ કે પછી ત્યાં અહીંયા પૂરું ભગવાનનો અભિષેક થતો તો એની પ્રસાદી છે સરસ મજાની. નથી એટલે હા ઓછો નથી એ હવે જવું હરિભક્ત જો આપણે ત્યાં મંદિરમાં એક સબસ્ક્રાઈબર મળ્યા છે. હું અહીંયાની જ છું, મહારાષ્ટ્રની જ છો. અહીંયા મોટી દઈને ગઈ આવું. તમારું નામ શું છે? હું તો નથી ઓળખતી તમને. દક્ષાબેન, થેન્ક યુ. તમને મળીને બહુ સારું લાગ્યું. બહુ સારું લાગ્યું. કેવા લાગે છે તમને અમારા વિડીયા? બહુ સરસ લાગે છે. હું તો રોજ જોઉં. રોજ જોવો છો? હમણાં અમે નથી નાખતા કારણ કે હમણાં જરાક કામ હતું ને એટલા માટે. કેરી બહુ સરસ છે. બહુ સરસ છે. આવજો અમારા ફાર્મ ઉપર. જરૂર. તમે ક્યાંના છો? વિદેશના છો? ના, અંજારના. આવજો અમારા વાડીએ. બાય.